ऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एजो रुद्रो देवता एका गायत्री छन्दः विष्णोऽनुष्टवः विश्वपङ्क्तयः सप्तानुष्टवो द्वे जगत्यो श्रीसाम्ब सदाशिवप्रीत्यत्ते शतरुद्रे जयजवाभिषेके विनियोगः अथ अंगन्यासकरन्यासः ओम अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः ओम दर्शपूर्णमासात्मने दक्षिणेभ्यां नमः ओम चातुर्मासात्मने मध्यमाभ्यां नमः ओम निरोधप्रतिबन्धात्मने नामिकाभ्यां नमः ओम ज्योतिष्ठोमात्मने कनिष्ठकाभ्यां नमः ओम सर्वयज्ञकर्त्वात्मने कल्पतरुपुष्टाभ्यां नमः ओम अग्निहोत्रात्मने हृदयाय नमः ओम दर्शपूर्णमासात्मने शिरसे स्वाहा ओम चातुर्मासात्मने शिखाय वषटो ओम निरोधप्रतिबन्धात्मने कवचाय हुम् ओम ज्योतिष्ठोमात्मने नेत्रत्रयाय वषटो ओम सर्वकर्तात्मने अस्त्राय वटो ओम भूर्भुवस्वरो आमितदिग्बन्धः ध्यानम् आपातालनवस्थलान्तभुवन ब्रह्माण्डमाविस्फुरज्योति स्वाडिकलिङ्गमौलिविलसत्पूर्णेन्दुकान्तामृतैः अस्तोकाप्लुतमेकमेशवनिशं रुद्रानुवाकाञ्जपन् ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्रो विजिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहावसितहित रुचावासमाना भुजङ्गैः कंठे कालाकवर्ता कलिता शशिकलाश्चण्डकोदण्डहस्ताः रक्षारुद्राक्षमालाः सुललिता वपुष्यान्भवा मूर्तिभेदाः रुद्राश्रये रुद्रसोक्तप्रकृतविभवानः प्रयच्छन्तु सौख्यम् शञ्च मे वयश्च मे प्रियञ्च मे कामच्च मे कामच्च मे सोमनसच्च मे भद्रञ्च मे श्रेयश्च मे वस्यच्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे दत्ता च मे क्षेमच्च मे धृतिश्च मे विश्वञ्च मे महच्च मे धवञ्च मे ज्ञातञ्च मे सूच्च मे प्रसूच्च मे धीरञ्च मे लयच्च मे ऋतञ्च मे वृतञ्च मे क्ष्मञ्च मे रामश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे भयञ्च मे सकञ्च मे शयनञ्च मे सुवचाच मे सदनञ्च मे ओम शांति शांति शांतिः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवतोदर्शवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः याद इषु शिवतमा शिवं शिवं बभूवते धनुः शिवाशरव्याया तव दयानो रुद्रमुडया याते रुद्रशिवा तनु रघोरा पापकाशिनी तया नस्तनवाशन्तमया गिरिशन्दाविजागधेः यामिषं गिरिशन्तहस्ते विवदशस्तवे शिवां गिरित्रतां गुरुमागंसेः पुरुषं जगता शिवेन नवजता आत्मा गिरिशाच्छा वदामसे यथा नः सर्वमिज्जगदक्ष्मं सुमना असततो अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहिंकुच्चाञ्जम्बयं सर्वाश्च याददान्यः असायातम्भो अरुणोत बभृस्सुमङ्गलः ये चेमागुं रुद्राविदो दिक्षु स्थिता सहस्रशो वैशाखं गीडयीमहे असव्यो वसुर्पतिनीलग्रीवो विलोहितः उदैनं गोवा अदृशन्नदृशन्नुदहार्यः उदैनं विश्वाभूतानि सृष्टो मृयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रपञ्चतन्मनस्तमुभयोराज्ञयोज्यां याश्च ते अस्ते स्वपराता भगवो वप अवतत्य धनुस्त्वं सहस्राक्षशतेषु देवे निषेधशल्यानामुखाशिवो नः सुमना भव विज्यं धनुः कपर्दिनो विशल्यो बाणभागं उता अनेशन्नस्येषव आपुरसरिषग्गलिः याते हेति विष्णुमास्ते बभूवते धनुः तस्मान् विश्वतस्मात्मयपरिभुजं नमस्ते अस्त्वायुधाय नाथाय दृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो एतिरस्मान् नक्तु विश्वतः अधो याशुस्तवारे अस्मन्निकेतम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय
श्रीमन्महादेवाय नमः। ओम नमो हिरण्यवाघवे जैनान्ये दिशाञ्चपतये नमो नमः। वृक्षेभ्यो निकेशेभ्यः पशूनां पतये नमो नमः। तत्पिञ्जराय श्रीमते पतीनां पतये नमो नमः। बब्लुषाय विद्याधिनीनां पतये नमो नमः। हरिकेशाय पवेतिने पुष्टानां पतये नमो नमः। भवस्य हेत्यै जगतां पतये नमो नमः। रुद्राय ददावने क्षेत्राणां पतये नमो नमः। सोताय हन्त्याय वनानां पतये नमो नमः। रागताय स्तपतये वृक्षाणां पतये नमो नमः। मण्डले वाणिजाय कक्षाणां पतये नमो नमः। भवन्तये वादिगोत्रतेजां पतये नमो नमः। उच्छैर्गोजाय क्रमन्ते पत्तेनां पतये नमो नमः। कृष्णवेदाय धावते सत्त्वनां पतये नमः। नमस्तहवाणाय व्याधिनां पतये नमो नमः। भगवान् शङ्किने तेनानां पतये नमो नमः। शङ्किने सुमते तस्कराणां पतये नमो नमः। वञ्चते परिवञ्चते स्थायुनां पतये नमो नमः। चेदवे परिचरारण्यानां पतये नमो नमः। सृगाविद्याशोकस्यावस्तदां पतये नमो नमः। जपद्यालक्यं दरव्यावृक्कुन्तानां पतये नमो नमः। उष्टेशने गिरिजनाय कुलञ्चानां पतये नमो नमः। वृषभध्यो धन्मादिभ्यश्चमो नमः। धन्मानेभ्यः प्रदानेभ्यश्चमो नमो नमः। आयच्छभ्यो विस्तृतभ्यश्चमो नमः। सुपद्याविद्यभ्यश्चमो नमो नमः। आसेनेभ्यश्चेनानेभ्यश्चमो नमः। सुपद्यो जाग्रद्भ्यश्चमो नमः। शिष्टभ्यो दावद्यभ्यश्चमो नमो नमः। सवाभ्यश्चवापतिभ्यश्चमो नमः। अश्वेभ्यो अश्वपतिभ्यश्चमो नमः। नमः व्याधिनेभ्यो विभज्यन्तेभ्यश्चमो नमो नमः। गगनाभ्यश्चग्रहेभ्यश्चमो नमो नमः। वृक्षेभ्यो वृषपतिभ्यश्चमो नमो नमः। व्रातेभ्यो व्रातपतिभ्यश्चमो नमो नमः। गणेभ्यो गणपतिभ्यश्चमो नमो नमः। विरूपेभ्यो विश्वरूपेभ्यश्चमो नमो नमः। महद्भ्यक्षुल्लकेभ्यश्चमो नमो नमः। रथेभ्यो रथेभ्यश्चमो नमो नमः। रथेभ्यो रथपतिभ्यश्चमो नमो नमः। सेनानिभ्यश्चमो नमो नमः। क्षत्रभ्यश्चङ्ग्रहेभ्यश्चमो नमो नमस्तक्षभ्योऽर्धकारेभ्यश्चमो नमो नमः। कुलालेभ्यः कर्मालेभ्यश्चमो नमो। पुञ्जष्टेभ्यो विशालेभ्यश्चमो नमो नमः। विष्णुभ्यो धर्मकुज्यभ्यश्चमो नमो नमः। मृगभ्यश्चमो नमो। ओष्ठभ्याश्वपतिभ्यश्चमो नमः। नमो भवाचन्द्राय नमः शर्वाय मजमते च नमो नीलग्रीवाय दकण्ठाय च नमः कवर्तने एजवर्तये च नमः सहस्राक्षाय तन्मने च नमो अग्रेशाय च विष्टाय नमो मेढष्टमाय च मते च नमो रस्त्वाय वामनाय च नमो बृहदे च वर्षे च मुद्दाय च मध्मने च नमो अग्राय च मध्यमाय च नमाय मे एजाय जनाय नमः शीघ्राय च शेभ्याय च नमः ओर्म्याय च वस्वन्याय च दस्याद्वेप्याय च नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय वरजाय नमो मध्यमाय च प्रगल्भाय नमो जगन्याय पद्याय नमः सौभ्याय च प्रतिर्याय नमो याम्याय च क्षेम्याय नमः उर्वर्याय च कल्याय नमः श्लोक्याय च वसान्याय नमो कन्याय च कक्षाय नमः श्रवाय च प्रत्यश्रवाय च नमः आजते एनाधराय नमः सोदाय वन्दने च नमः प्रविणे च पुरोदने च नमः बिल्विने च कवचने च नमः श्रुताय श्रुतवेदाय च नमो आनन्दभ्याय च अनन्याय च नमो दृष्टवे च प्रवेजाय च नमो दूताय च रोहिताय च नमो नृसिंहिणे शेषवते च नेक्षणे स्वायुधाय च तन्मने च नमः श्रुत्याय च पत्याय च नमः कात्याय च नेप्याय च नमः श्रोत्याय च रजस्याय च नमो नाद्याय च वेशन्ताय च नमः कोप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युज्याय च नमः ऐद्र्याय च दप्याय च नमो वात्याय च रेष्माय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय वजमते च नमः उग्राय भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च वणे च वृक्षेभ्यो ऋगेशेभ्यो नमस्ताराय नमः शम्भवे च वयो भवे च नमः शङ्कराय च महेस्कराय च नमः शिवाय च शिवतराय च नमस्तेत्याय च गौल्याय च नमः पार्याय च वार्याय च प्रथमचोत्रणाय च नमः दार्याय च नाद्याय च नमः चित्वाय च वेण्याय च
नमस्य गत्याय प्रवाक्याय च नमो हिरण्याय च प्रत्यागलकं क्षयणाय नमः कवर्तने च बलस्तये च नमो गोष्ठ्याय गुह्याय च नमः सल्व्याय गेह्याय च नमः काट्याय कक्वनेष्ठाय च नमो प्रलयाय च निष्पेयाय च पाकुंसव्याय च रजस्याय च नमः शुष्काय च हरित्याय च नमो लोप्याय च लोप्याय च नमो ओर्म्याय च नोर्म्याय च वर्ण्याय च वर्णेज्याय च नमो विक्रमाणाय च विक्रणे च नमो अक्षितते च प्रक्षितते च नमो गर्गेभ्यो देवानागृतेभ्यो नमो विक्षेणिकेभ्यो नमो चिन्मत्केभ्यो नमः निहतेभ्यो नमः विवत्केभ्यः द्रावे अन्धस्पतिर्दरिद्रं नीर्लोकिता येषां प्रजानामेषां पशूनामाभेर्मानोपो येषां किञ्चन ममतो यादे रुद्रशिवा आदनो शिवा विश्वाकवेदसीः शिवार्धश्च वेदते धियानामृतजेपसे इमा गुरुद्रातपसे कवर्तने क्षेद्वेदामृपनामहेमतिं यथा नत्यजपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्नादरं पुराणोद्रोदनो वयस्पदे क्षेद्वेदामनसा विधेमते यच्छं योश्चमनाजे वेदस्यामार्दमनेतो मानवहान्तमतमानार्पकं मानमुक्षन्तमतमानमुक्षतं मानवदेह पितरं मोदमातरं प्रियामानस्तवो ओर्द्रेश मानस्तोकेतनयास्मानो गोष्मानस्त्वेतरेशः ईदानुमानद्रवमितावतेर्वक्षन्ता मनसा विधेमते आराप्ते गोभ्यमर्सोदग्ने क्षेद्वेदान्तसाक्षादनो प्रोकिदान् जन्मा यच्छद्विवर्गाः तते एतङ्गत्वरुन्नामेन्मुग्रं वडाजलत्रेर्दत्तवानोन्यन्ते स्पन्दसेनाः प्रणोदस्ते एतृक्षो प्रदेश्याधर्मते नगायोः अवस्थिरामगस्तवेडस्तागादनया पडया मेडुष्टमाजपतमाजपोणस्तवना भव परमे वृक्षा इधन्यदा कृत्यं भजानाजमनाकं बिभ्रदागके